पूर्वाणं पूर्वाभिकपन्नासहस्रं चतुर्भुजं तत्क्षामधिषवर्गधारिणं काम्भोजने श्यामवनिपादवसगोत्रपादवसंवत्सरे श्रावणमासपक्षे अष्टम्यां प्रवासरे स्वादिनक्षत्रजातले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य प्राग्भागे पक्षकोणाकारं करे स्थापितासीसा प्रतिमारूपेण शुक्रग्रहमावाहयामि स्थापयामि पूजयामि तदङ्गा शनिग्रहम् शनि अधिष्ठेय तारये शनिध्यानं प्रवक्ष्यामि प्राणी पीडोपा शान्तये आया मार्ताण्ड संभूतं तं नमामि शनेश्वरं भवस्वः शनेश्वरग्रहे नागच्छा शनेश्वरग्रहं नीलवर्णं नीलगन्धं नीलपुष्पं नीलमाल्यां फलधरं नीलचन्द्रध्वजपताकां तदङ्गा राहुग्रहं राहु अरिष्टेतु संप्राप्ते राहु पूजाञ्च कारये राहुध्यानं प्रवक्ष्यामि चक्षुः पीडोपा शान्तये सः राहुग्रहे चागच्छा राहुग्रहं नीलवर्णं नीलगन्धं नीलपुष्पं नीलमाल्यां फलधरं नीलचन्द्रध्वजपताकां तदङ्गा केतुग्रहं केतु अरिष्टेतु संप्राप्ते केतु पूजाञ्च कारये केतुध्यानं प्रवक्ष्यामि ज्ञान पीडोपा शान्तये परासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् ॐ भूर्भुवस्सुवः केतुग्रहे चागच्छा केतुग्रहं चित्रवर्णं चित्रगन्धं चित्रपुष्पं चित्रमाल्यां फलधरं चित्रचन्द्रं वरदराकालिशोऽभिजगतिविस्मारणमेव दक्षिणपूर्वान् गजास्तनं दक्षिणाभिमुखं मन्त्रवेद्वेषाद्विवाहं ददातं विगोत्रकाक्षणामसंवत्सरे चैत्रमासे कृष्णपक्षेतुर्दश्यां विवासरेवति नक्षत्रजातकं कालिदासुवेक्तं सिंहासनग्रहमन्तरपुष्पमस्मिन् सूर्ये विद्यमानस्य सकल ग्रहदोषनिवारणपरिहारसिद्ध्यर्थे आदित्यानान्तरः पूजात्मनत्वयात्मकर्ष्ये लक्ष्मीं प्रसीदहृदं ममतां शरण्ये ॐ अस्मिन् कुम्भे वरुणाय नमः पुण्डरीकाक्षाय नमः वाणीहिरण्यामि ज्ञानं समर्पयामि पंचोपचारान् समर्पयामि गन्धपुष्पधूपदीपोत्तर्याः सर्वोपचाराः तदङ्गा देवी अभिषेकपूजां च करिष्ये नापघटिकान् भूषिण्डीं शिरः शङ्खं सन्धतिस्त्रनैस्त्रिनयनं सर्वाङ्गभूषावृता नीलाश्माधुलिमास्य पाददशकां सेवे महादण्डं शक्तिमसीचर्मजलजं घण्टां सुराभाजनं शूलां पाशसुदर्शने च दरितां हस्तैर्प्रगालप्रभा सेवे सैर्विमर्दनीह महालक्ष्मीं सरोजस्थितां दत्ताशूलहासले शङ्खमुसले चक्रं ददस्सायका ॐ श्री विरासवत्देव्यै गन्धादिसर्वतीर्थेभ्यः आनितं तोयवत्तरं पदाद्यन्ते प्रदस्यामि गृहाण परमेश्वरी श्रीमहिषाधरमर्दिने कर्पूरेण सुगन्धेन वासिनं स्वादुशीतलं तोयमाचमनीयार्दं गृहाण परमेश्वरी उपचारिकेण स्नानं कलशतीर्थంతో అభిషేకం చేస్తూ ఉంటాడు కలశం తీసుకో బాగా ఇంకో కలశం ఉంటుంది ఇక్కడ నా గుళ్ళే రా ఓం సహనా భవతు సహనో భునస్తు సహ వీర్యం కరవావహై తేజస్వినావతీతమస్తు మా విద్విషావహై ఓం శాంతి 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 श्रीमहिषासुरमर्दिने देव्यै नमः रुद्रोदकेन स्नपयामि अथ पंचामृतस्नानम्
विश्वतः सोमवृष्णियम् सभावाजस्य सङ्गते ॐ दधिक्रावन्नो अकारसन्धिष्णारस्वस्य वाजिनः सुरभिनो मुकाकरत्राम आयगं शितारिहत शुक्रमसे ज्योतिरसे तेजसे देववत्सवितात् पुनः त्वच्छिद्रेण पवित्रेण वसा सूर्यस्य रश्मिभिः ॐ मधो वातारुदयते मदक्षयन्ति सिन्धवः माध्वेन सन्तौषधीः मधुनक्तामुदोषसी मधुमात्तार्थिवगं रजः मधुद्योरस्तु नः पिता मधुमाण्डवनस्पते मधुमागम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः ॐ स्वादोपवस्वदिव्याय जन्मने स्वादुर्मित्राय सुहावीतु नाम्ने स्वादुर्मित्राय वर्णाय वायवे बृहस्पते मधोमागम् अदाभ्यः पुष्पिनी बृहस्पते प्रसादास्तानामञ्चन्द्रः श्रीमहिषाधरमद्धिङ्गै नमः फलोभयेन स्नपयामि ॐ आवाहिष्ठामयो भवस्तानवोऽध्येतदातना महेरणाय दक्षसे यारशिवदमारधनं यज्ञाय गातं यज्ञपति स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्दिगातवेषजं षण्णास्तद्विपदे षण्डदुष्पदे ॐ शान्तिः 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 కింది కూర్చొని పట్టుకో భవానీ रामयो भगस्तानमूर्धेतदाधना महेरणाय दक्षसे यो शिवतमोरथस्तस्य भाजयते हनः उषतीरिव मामनः वधा आपोजनयदाचनः श्रीमहिषासुरमर्धिनीयै नमः शुद्धोदकेन स्नपयामि మళ్ళీ నీళ్ళలో పసుపు నీరు కుంకుమ నీరు కలుపుకోండి ఒక చెంబులో పసుపు నీరు ఒక చెంబులో కుంకుమ నీరు वेदसे सुनवाम सोममराति यतो निदहाति वेदः सनः पर्षदति दुर्गाणि विश्वानादेव सिन्धं दुरिताग्निः तामग्निवर्णां तपसां ज्वलन्तीं वैरोचनीं कर्मफले सदृष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुनरसिजरसे नमः अग्ने त्वं पारयानव्य अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा भोश्च पृथ्वी बहुला न उर्वी भवतो गायतनयाय संज्ञो विश्वानि नो दुर्गः जातमेधः सिन्धूनाम् पृतनाजितनुं सहमानमग्रमग्निगुं भवे मा परमासधस्तात् सनः पर्षदति दुर्गाणि विश्वाक्षामा देवो अधिदुरिताग्निः प्रत्याशिकमेभ्यो अध्वरे सुनासत्सहोत्सानं यस्य सत्सि स्वाञ्चाग्ने तनवं विप्रयस्वाभ्यं च
च सौभागमयजस्व गोपिष्टमयि जानिषिक्तं तमेन्द्रो विष्णोरणसञ्चरेम नाकस्य पृष्ठमभिवासं हासनो वैष्णवीं लोक इह माधयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो ॐ शान्ति शान्ति शान्तिः। ఇందా పుష్పార్చన చేస్తారు కదా అప్పుడు ఒక్కొక్కటి పెడతారు. సరిపోవు కదా. महत्यै नमः ॐ चेतनायै नमः ॐ मायायै नमः ॐ महागौर्यै नमः ॐ महाबुद्ध्यै नमः ॐ महाकाल्यै नमः ॐ महाबलायै नमः ॐ महासुधायै नमः ॐ महानिद्रायै नमः ॐ महामुद्रायै नमः ॐ महादयायै नमः ॐ महालक्ष्मी नमः ॐ महाभोगायै नमः ॐ महामोहायै नमः ॐ महादुर्ग्यै नमः ॐ महाघोरायै नमः ॐ महादंष्ट्रायै नमः ॐ महाकान्त्यै नमः ॐ महास्मृत्यै नमः ॐ महासंस्थानायै नमः ॐ महारवायै नमः ॐ महारोषायै नमः ॐ महायुधायै नमः ॐ महाबन्धनसंहार्यै नमः ॐ महाभयविनाशिन्यै नमः ॐ महानेत्रायै नमः ॐ महावक्त्रायै नमः ॐ महावक्षसे नमः ॐ महाबुधायै नमः ॐ महामहीरुहायै नमः ॐ पूर्णायै नमः ॐ महाछायायै नमः ॐ महानघा ॐ महासरायै नमः ॐ महासुरग्ने नमः ॐ महात्यै नमः ॐ पार्वत्यै नमः ॐ चच्चिदायै नमः ॐ शिवायै नमः ॐ महाक्षान्त्यै नमः ॐ महाभ्रान्त्यै नमः ॐ महामन्त्रायै नमः ॐ महामयायै नमः ॐ महाकुलायै नमः ॐ
महालोलायै नमः ॐ महामयायै नमः ॐ महाफलायै नमः ॐ महानिलयायै नमः ॐ महाशिलायै नमः ॐ महाबलायै नमः ॐ महाकालायै नमः ॐ महाचित्रायै नमः ॐ महासेतवे नमः ॐ महाहेतवे नमः ॐ यशस्वित्यै नमः ॐ महाविद्यायै नमः ॐ महासाध्यायै नमः ॐ महासत्यायै नमः ॐ महागत्यायै नमः ॐ महासुनित्यै नमः ॐ महाविस्वप्ननाशिन्यै नमः ॐ महामोक्षप्रदायै नमः ॐ महाभक्षायै नमः ॐ महायशस्वित्यै नमः ॐ महाभद्रायै नमः ॐ महावाक्यै नमः ॐ महारोगविनाशिनः ॐ महाकरायै नमः ॐ महाकारायै नमः ॐ महामार्गे नमः ॐ केसर्यै नमः ॐ महाक्षेमङ्कर्यै नमः ॐ महाक्षमायै नमः ॐ ऐश्वर्यप्रदायिन्यै नमः ॐ महाविशाग्नै नमः ॐ विशदायै नमः ॐ महादुर्गविनाशिन्यै नमः ॐ महावर्षायै नमः ॐ महातत्त्वायै नमः ॐ महाकैलासवासिन्यै नमः ॐ महासुभद्रायै नमः ॐ सुभगायै नमः ॐ महाविद्यायै नमः ॐ महासत्यायै नमः ॐ महाप्रत्यग्गिरायै नमः ॐ महानित्यायै नमः ॐ महाप्रलयङ्कारिण्यै नमः ॐ महाशक्त्यै नमः ॐ महात्यै नमः ॐ महामन्थरकारिण्यै नमः ॐ महादेव्यै नमः ॐ महालक्ष्मी नमः ॐ महात्रे नमः ॐ महापुत्रायै नमः नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि धूपम् आग्रापयामि ముందుకు వచ్చాయి. ఓం మానసంజయ జాతవే దోగానశ్వంవర సంజయ దోవి భరజ్ఞానహి శ్రీయామాపరిపాదయ సంభాజంతవిడాదిఖ్యాభీతే స్యాతనో గృహే లక్ష్మీరాస్తస్యాం గీతయామాశకం ప్రధామసి ధూపమాగ్రాపయామి ప్రత్యక్షదీపం దర్శయామి ధూపదీపానంతరం యుద్ధాచమనీయం సమర్పయామి నైవేద్యం సమర్పయామి अभिप्रवज्ञागहि श्रियामापरिपातया ॐ श्रीमहिषासुरमध्यञ्जै नमः हरिगिरिनन्दिनि नन्दितमेधिनि विश्वविनोदिनि नन्दिनुते गिरिवरविन्ध्यशिरोधिनि वासिनि विष्णुविलासिनि विष्णुनुते भगवति हेशिति कण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते
जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते जय रम्यसुते सुरवरवर्षिणि दुर्धरदर्शिनि दुर्मुखमर्षिणि हर्षिशिरोमणि तुङ्गहिमालय शृङ्गनिजालय मध्यगते मधुमधुरे मधुकैटभञ्जिनि कैटभञ्जिनि रावन्धिनि शैलसुते शान्तिमङ्गलविराजनदीपं दर्शयामि प्रार्थनपूर्वक नमस्कारान् समर्पयामि भोजनं विश्वपालिनी माता की ఫస్ట్ అమ్మవారికి అబ్బా నీళ్ళు దిక్కునా సర్వమంగళమాంగళ్యే శ్రీ సర్వార్థసాధకే శరణ్యేత్రై భగే దేవి నారాయణి నమోస్తుతే అక్షతలు తీసుకోండి కొద్దిగా మొదటి పాదాలను వేసుకునండి శ్రీ సదేవరంజనాభ్యాం నమః అనంతరభ్రష్టాభ్యాం నమః శ్రీ సీతారామాభ్యో నమః सर्वेभ्यो महाजनेभ्यो भागवतेभ्यो नमः इति नमस्कारं कुर्यात् नमस्कारं చేసుకోండి सुरज्ञाहमेव पृष्ठभे कौर्वाभेवदासवरचिन्तहासने विनियोगः अनन्तासनाय नमः भगवस्वरोम अक्षतुल తీసుకోండి शुभाभ्यां दशमे शोभने मंगले मुहूर्ते द्रव्यायां शुभोद्दीपे भरतवर्षे वरदगण्डैकाभ्ये दक्षिण दिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्णकावेर्योर्मध्यदेशे भगवत् श्री विश्वावसुना ब्रह्मत्रे दक्षिणायने शरदृतौ आश्वीजमासे शुक्लपक्षेभ्यां महन्नवमी नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे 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 नमः ॐ ध्यातवेदसे सुनवामसो ममनाति यतो निदहाति वेदः समपरिषदति दुर्धानि विश्वानावेव सिन्धुं द्वैतात्यग्निः तामद्विवर्णां तपसां ज्वलन्ते वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्मान् स्वस्तिभिरति दुर्गानि विश्वा भूश्च वृद्धे बहुधा नमुर्वे भवातो मायतनयाय शन्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननाभातविदादिमर्षि अग्ने अत्रिवन्मनसा गणोनास्माकं भवत्यभिददातनूनान् हृदयादिदमुं सहमानमग्रमग्निगुं भवेमा परमासुधस्तादो सनः परिषदति दुर्गानि विश्वाक्षामादेव अतिदुरिताच्चिग्निः प्रत्योषिकमेभ्य अध्वरेशनासुत्सहोत्सारं यमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो ॐ श्रीं श्रियै नमः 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 ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां इन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमनावः ताम् आवह जातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यं विद्धेयं ज्ञानश्वं प्रदमद्यां हस्तिनाथप्रबोधिनीं प्रियं देवीमुपध्वजे श्रीर्मा देवीं सदा स्मितां हिरण्यप्राकारामाभ्यां जगत्ते कृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपध्वजे विद्यवर्णे तपसोऽधिजातो वनस्पतिस्तवरुक्षोऽधिबिल्वः तस्य फलानि तपसानदन्तमायान्तरायास्य बाह्या लक्ष्मीः उपैगमां देवजगत्येर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिरास्तेऽस्मिन् कीर्तिवृद्धिं ददातु मे
शुक्तिराधात्मराज्येष्ठां लक्ष्मीं नाशयाम्यहम् अहोदिनसमृद्धिं च सर्वां विर्नुदमे दुहात् गन्धद्वारान्दुरादर्शां नित्यपुष्टां कलेशिनीम् ईश्वरीं सर्वभूतानां प्रामिहोपद्वये श्रियम् मनसत्काममागोदिवाचः सत्यमशीमहि पशूनां प्रोपमन्यस्य मयिश्रे श्रयतां यशः कर्तमेन प्रजाभूतामहि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्वसञ्जाते चिक्लीतवसने गृहे निजदेवीं मातरं प्रबोधां गाव स्वस्वान् विद्धेयं पुरुषारः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी कृष्णकोले पद्मादवद्धं महि सन्निधत्स्वा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि धन्नालक्ष्मी प्रचोदयात् ॐ शान्ति शान्ति शान्तिः नमस्कारं చేసుకోండి जय పూజ సాయంకాలం 7 గంటలకు గది పూజ సాయంకాలం 7 గంటలకు అందరూ